अथ 17 सर्गः। ततः कुमुदषण्डाभो निर्मलम् निर्मलोदयः प्रजगामनभश्चन्द्रो हंसो नीलमिवोदकम् साचिव्यमिव कुर्वन् स प्रभया निर्मलप्रभः चन्द्रमा रश्मिभिः शीतैः सिषेवे पवनात्मजम् सददर्श ततः सीताम् पूर्णचन्द्रनिभाननाम् शोकभारैरिवन्यस्ताम् भारैर्नावमिवाम्भसि दिदृक्षमाणो वैदेहीम् हनूमान् मारुतात्मजः सददर्शा विदूरस्था राक्षसीर्घोरदर्शनाः एकाक्षीमेककर्णाम् च कर्णप्रावरणाम् तथा अकर्णाम् शङ्कुकर्णाम् च मस्तकोच्छ्वासनासिकाम् अतिकायोत्तमाङ्गीम् च तनुदीर्घशिरोधराम् ध्वस्तकेशीम् तथा केशीम् केशकम्बलधारिणीम् लम्बकर्णललाटाम् च लम्बोदरपयोधराम् लम्बोष्ठीम् चिबुकोष्ठीम् च लम्बास्याम् लम्बजानुकाम् ह्रस्वाम् दीर्घाम् च कुब्जाम् च विकटाम् वामनाम् तथा करालाम् भुग्नवक्त्राम् च पिङ्गाक्षीम् विकृताननाम् विकृताः पिङ्गलाः कालीः क्रोधनाः कलहप्रियाः कालाय समहाशूलकूटमुद्गरधारिणीः वराहमृगशार्दूलमहिषाजशिवामुखाः गजोष्ट्रहयपादाश्च निखातशिरसोपराः एकहस्तैकपादाश्च खरकर्ण्यश्वकर्णिकाः गोकर्णीरहस्तिकर्णीश्च हरिकर्णीस्तथा पराः अतिनासाश्च काश्चिच्च तिर्यङ्नासा अनासिकाः गजसन्निभनासाश्च ललाटोच्छ्वासनासिकाः हस्तिपादा महापादा गोपादाः पादचूलिकाः अतिमात्रशिरोग्रीवा अतिमात्रकुचोदरीः अतिमात्रास्य नेत्राश्च दीर्घजिह्वाननास्तथा अजामुखीर्हस्तिमुखीर्गोमुखीः सूकरीमुखीः हयोष्ट्रखरवक्त्राश्च राक्षसीर्घोरदर्शनाः शूलमुद्गरहस्ताश्च क्रोधनाः कलहप्रियाः करालाधूम्रकेशिन्यो राक्षसीर्विकृताननाः पिबन्ति सततम् पानम् सुरामांससदा प्रियाः मांसशोणितदिग्धाङ्गीर्मांसशोणितभोजनाः ताददर्शकपिश्रेष्ठो रोमहर्षणदर्शनाः स्कन्धवन्तमुपासीनाः परिवार्य वनस्पतिम् तस्याधस्ताच्च ताम् देवीम् राजपुत्रीमनिन्दिता लक्षयामास लक्ष्मीवान् हनूमान् जनकात्मजाम् निष्प्रभाम् शोकसन्तप्ताम् मलसङ्कुलमूर्धजाम् क्षीणपुण्याम् चिताम् भूमौ तारान् निपतितामिव चारित्रव्यपदेशाढ्याम् भर्तृदर्शनदुर्गताम् भूषणैरुत्तमैर्हीनाम् भर्तृवात्सल्यभूषिताम् राक्षसाधिपसमृद्धाम् बन्धुभिश्च विनाकृताम् वियूथाम् सिंहसमृद्धाम् बद्धाम् गजवधूमिव चन्द्ररेखाम् पयोदाम् ते शारदाभ्रैरिवावृताम् क्लिष्टरूपामसंस्पर्शादयुक्तामिव वल्लकीम् सताम् भर्तृहिते युक्तामयुक्ताम् रक्षसाम् वशे अशोकवनिका मध्ये शोकसागरमाप्लुताम् ताभिः परिवृताम् तत्र सग्रहामिव रोहिणीम् ददर्श हनुमांस्तत्र लतामकुसुमामिव सामलेन च दिग्धाङ्गी वपुषा चाप्यलङ्कृता मृणालीपङ्कदिग्धेव विभाति च न भाति च मलिनेन तु वस्त्रेण परिक्लिष्टेन भामिनीम् संवृताम् मृगशावाक्षीम् ददर्श हनुमान् कपिः ताम् देवीम् दीनवदनामदीनाम् भर्तृतेजसा रक्षिताम् स्वेन शीलेन सीतामसितलोचनाम् ताम् दृष्ट्वा हनुमान् सीताम् मृगशावनिभेक्षणाम् मृगकन्यामिव त्रस्ताम् वीक्षमाणाम् समम् ततः
दहन्तीमिव निःश्वासैर्वृक्षान् पल्लवधारिणः सङ्घातमिव शोकानाम् दुःखस्योर्मिमिवोत्थिता ताम् क्षमाम् सुविभक्ताङ्गीम् विना भरणशोभिनीम् प्रहर्षमतुलम् लेभे मारुतिः प्रेक्ष्य मैथिलीम् हर्षजानि च सोऽश्रूणि ताम् दृष्ट्वा मदिरेक्षणा मुमोच हनुमांस्तत्र नमश्चक्रे च राघवम् नमस्कृत्वाथ रामाय लक्ष्मणाय च वीर्यवान् सीतादर्शनसंहृष्टो हनुमान् संवृतोऽभवत्। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 17 सर्गः।